श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः गुरु तदस्य जदवैश्यः पदभ्यागुंशूदरो अजायत। धूपमाघ्रापयामि चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायत। श्रोत्राद्वा इष्टपराणश्च मुखाद्गनिरजायत। दीपं दर्शयामि दीपानान्तरेण महानैवेद्यं निवेदयामि। ॐ अन्नपदेन्नस्य अनुदेच्छनमेव स्यशुकमेनाः प्रप्रदातारन्तारिख ऊर्जन्नुदेहितविपदे चतुःपदे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष्य धेनुमुद्राम् अमृते कृत्य ग्रासमुद्रां प्रादर्शयेत्। सत्यन्त्वरतेन परिगिञ्चामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि। आता माध्यान्ह आरती सुरू होत आहे। सर्वांनी एका सुरात आरती म्हणावी। अभी माध्यान्ह आरती शुरू हो रही है, आप सब एक सुर में आरती गाइए। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। जीवन पंचारती करो बाबा से आरती करो, साईं से आरती करो, बाबा से आरती। उठा उठा हो बांधव वाळू हार माधव, साईर माधव वाळू हार माधव। करणे आसेर मन पाहु गंभीर हे ध्यान, साईंचे हे ध्यान पाहु गंभीर हे ध्यान। कृष्णनाथा दत्त साई जडो चित्त तुझे पाये चित्त बाबा पाये जडो चित्त तुझे पाये आरती साई बाबा सौख्य दातार देवा चरण रजातले द्यावा दासा विसावा भक्ता विसावा आरती साई बाबा काळुनी आनंद सस्वरूपी राहे दंग मुमुक्ष जनादावे निज डोळा श्रीरंग डोळा श्रीरंग आरती साई बाबा जया मने जैसा भाव तया तैसा अनुभव दाविसे दया भना ऐसे तुझे हे माव तुझे हे माव आरती साई बाबा तुमचे नाम ध्याता हरे संस्कृति व्यथा अगाध तव तरणे मार्ग दाविसे अनाथा दाविसे अनाथा आरती साई बाबा कलियुगे अवतार सगुण परब्रह्म साचार अवतीर्ण झालासे स्वामी दत्त दिगंबर दत्त दिगंबर आरती साई बाबा आठा दिवसा गुरुवारे भक्त करे देवारे प्रभु पद पहावया भव भय निवारे भय निवारे आरती साई बाबा माझा निज द्रव्य ठेवा तव चरण रज सेवा मागणे हेची आता तुम्हा देवाधिदेवा देवाधिदेवा आरती साई बाबा इच्छित दिन चातक निर्मल तोय निज सुख पाजावे माधवाया सांभाळ आपुले भाक आपुले भाक आरती साई बाबा सौख्य दातार देवा चरण रजातले द्यावा दासा विसावा भक्ता विसावा आरती साई बाबा जय देव दत्ता अवधूता हो साई अवधूता जोडणी करतव चरणी ठेवी तो माथा जय देव अवतरसे तू येता धर्माते ग्लानी नासिका नाही तो लाविसी निज भजनी दाविसी नानता हो साई अवधूता जोडून करतव चरणी ठेवी तो माथा जय देव वेदन तत्वे हिंदू यवनांचा काही धावायासी झाला पुनरपि नरदेही पाहसी प्रेमाने तो हिंदू यवनाही दाविसी आत्मत्वाने व्यापक हा साई जय देव दत्ता अवधूता हो साई अवधूता जोडणी करतव चरणी ठेवी तो माथा जय देव देवा साई नाथा त्वद्वदनत भावे परमाया मोहित जन भोजन धनिवावे त्वत्कृपये सकलांचे संकट निरसावे देशिल तरी दे त्वद्यश कृष्णाने गावे। जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा जय देव शरणे माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर। शुद्ध बंदे चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा। याहो याहो अवघे जन करो बाबा से वंदन साई सी वंदन करो बाबा सी वंदन। गणु मने बाबा साई धाव पाव माझे आई पाव माझे आई धाव पाव माझे आई। झाले लोटांगण वंदिन चरण डोळ्याने पाहिल रूप तुझे प्रेमे आलिंगन आनंद मोजन भावे वाढन म्हणे नाम। त्वमेव माता पिता त्वमेव त्वमेव बंधु सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभाव करोमि यज्ञं सकल परस्मै नारायणाय समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। श्री गुरुदेव दत्त हरि ओम। यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन् तेहनाकं महिमान सजन्त यत्र पूर्वे साध्या सन्त देवाः। ॐ राजाधिराजाय प्रसय्य साहिरे नमो वयं वै श्रवणाय कुर्महे। समे कामान काम कामाय मह्यं कामेश्वरो वै श्रवणो ददातु। तुमे राज वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोजं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यार ईश्या सार्वभौम सार्वा विशान्तार्धा परार्धात् त्रिदेव्यै समुद्रपर्यन्ताय एकराडितपेश श्लोक विदितो मरुतः परमेष्टारो मरुतस्यावसंग्रहे आविश्वस्य कामपरेर्विश्वे देवा सभासदयते। श्रीनारायण वासुदेवाय सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। अनंता तुला ते कसे रे स्तवावे अनंता तुला ते कसे रे नमावे। अनंता मुखांचा शिरेशेष गाता नमस्कार साष्टांग श्री साईनाथा। स्मरावे मने त्वत्पदा नित्य भावे पुरावे तरी भक्तिसाठी स्वभावे। करावे जगाता रुनी मायताता नमस्कार साष्टांग श्री साईनाथा। वसे जो सदा दावया संत लीला दिसे अन्य लोका परिजो जनाला। पर्यंतरी ज्ञान कैवल्य दाता नमस्कार साष्टांग श्री साईनाथा। कराला धराजन महामानवाचा निरासार्थका साधने भूत साचा। करो साई प्रेमा गळाया अहंता नमस्कार साष्टांग श्री साईनाथा। करावे करी सान अल्पज्ञ माला। करावे आम्हा चिंबो निघाला मुखी घाल प्रेमे खरा ग्रास हाता। नमस्कार साष्टांग श्री साईनाथा सुराधिक ज्यांच्या पदावंदिताते शुकाधिक ज्यांचे समानत्व देते प्रयागारी तीर्थे पदे नम्र होता। नमस्कार साष्टांग श्री साईनाथा तुझ्या ज्या पदा पाहता गोपबाले सदा रंगलेचे स्वरूपे मिळाले करी रास क्रीडा सवे कृष्णनाथा। नमस्कार साष्टांग श्री साईनाथा तुला मागतो मागणे एक द्यावे करा जोडी तो दीन अत्यंत भावे कवी मोहनी राज हातारी आता। नमस्कार साष्टांग श्री साईनाथा। ऐसा येवा साई दिगंबरा अक्षय रूप अवतारा सर्व हि व्यापक तो श्रुति सारा अनुसया त्रिकुमारा बाबा येवा। काशी स्नान जप प्रतिदिवसे कोल्हापुर भिक्षेसे निर्मल नदी गंगा जलप्राशे निद्रा माहुर देशे ऐसा येवा। जोळे लोपत सेवा करे त्रिशूल डमरू धारे भक्ता वरद सदा सुखकारे देशील मुक्ते चारे ऐसा येवा। पाये पादुका जपमाला कमंडलो मृगछाला धारण कर सेवा नागजटा मुकुट शोभतो माथा ऐसा येवा। तत्पर तुझ्या जय ध्याने अक्षय त्यांचे सदने लक्ष्मी वास करे विनरजने रक्षसी संकट मारुनी ऐसा येवा। या पर ध्यान तुझे गुरुराया दृश्य करे नयनाया पूर्णानंद सुखे काया लाविसी हरि गुण गाया ऐसा येवा। साई दिगंबरा अक्षय रूप अवतारा सर्व हि व्यापक तो श्रुति सारा अनुसया त्रिकुमारा बाबा येवा। सदा सत्स्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थान संहार हेतुं स्वभक्तेच्छयामान सौन्दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं भवद्भाव सविधवं समार्तन्यविद्यं मनोवागतीतं निर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथं भवाम्भोधिमग्नार्चितानां जनानां स्वपादाश्रितानां स्वभक्ति प्रियाणां स्वबुद्धारणार्थं करौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं सदानीं वृक्षस्य मूलाधिवासात् सुधाश्राविरन्ते समप्यप्रियन्तं तरुकल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्याति सेवा ऋणाकुर्वता मुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं अनेकाश्रुतातर्क्यलीलाविलासै समावेशुदेशान् भास्वप्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथं सदा विश्रमाराममेवाभिरामं। सदा सज्जनैः संस्तुतं सन्नमदभि जनामोददं भद्रभद्रप्रदन्तं नमामीश्वरं सद्गुरुं सायिनाथम्। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनासं मुनितः प्रभोऽहं नमामीश्वरं सद्गुरुं सायिनाथं। श्री साई सद्गुरुमानिरेखिलनृणां सर्वार्गसिद्धिप्रद युष्मत्पादयत्र भावमतुलं भ्राता विवक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रावृतोऽस्मि प्रभो श्रीमत्साई परेश पादकमला नान्यच्छरण्यं मम साई रूपधर राघवोत्तम भक्तकाम विमुदध्रुवं प्रभो माययोपहत चित्तशुद्धये चिन्तयाम्यहमर्निशं मुदा शरत्सुधांशु प्रतिमं प्रकाशो कृपातपात्रं तव सायिनाथ। त्वदीयपादाब्जसमाश्रितानां स्वच्छाययातामपाकरोतु उपासनादेवत सायिनाथ स्तवैर्मयोपासनिनास्तुतस्वं रमे मनो मे तव पादयुग्मे भृङ्गो यथा ते मकरन्दलुब्धः अनेकजन्मार्जितपापसंशयो भवेद्भवत्पादसरोजदर्शनात्। क्षमस्व सर्वान् अपराधपुण्यकान् प्रसीद साई सद्गुरो दयानिधे। श्री साईनाथ चरणामृतपूतचित्तः सत्पादसेवनरतः सततं च भक्त्या संसारजन्यदुरितोद्भवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति। स्तोत्रमेतत्परे भक्त्या यो नरस्तन्मनः सदा सद्गुरो साईनाथस्य कृपापात्रं भवेत् ध्रुव। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परार्थं विहितं विहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री प्रभो साईनाथ। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।